देव मंत्र। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं सबसि भयं मे समुपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समय स्वाहा। ओम ऐं ह्रीं श्रीं धुं
उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठ पुरुषे किं स्वपसि भयं मे समुपस्थितम् यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्व
उत्तिष्ठपुरुषी किं सवसि भयं मे समोपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्वाहा। ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठपुरुषी किं सवसि भयं मे समोपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्वाहा। ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठपुरुषी किं सवसि भयं मे समोपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्वाहा। ॐ ऐं ह्रीं श्रीं धुं उत्तिष्ठपुरुषी किं सवसि भयं मे समोपस्थितं यदि शक्यम् अशक्यं वा तन्मे भगवती समयस्वाहा।